ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं
त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै
प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ श्रीं ह्रीं क्लीं त्रिभुवनमहालक्ष्म्यै अस्माकं दारिद्र्यै नाशायै प्रचुरधनं देहि देहि क्लीं ह्रीं श्रीं ॐ